प्रार्थनां मसाकं सर्वे गायन् वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। भाष्यकारं वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। वदामि संस्कृतं नित्यं पठामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। अद्य प्रसूना अपि आगतवती। अद्य गुरुवासरः, श्वः शुक्रवासरः भविष्यति। अद्य गुरुवासरः अस्ति, श्वः शुक्रवासरः भविष्यति। ह्यः अद्य गुरुवासरः, ह्यः बुधवासरः आसीत्। परश्वः अद्य गुरुवासरः, परश्वः परश्वः शनिवासरः शनिवासरः भविष्यति भविष्यति। अद्य गुरुवासरः, परह्यः मङ्गलवासरः आसीत्। अद्य गुरुवासरः, प्रपरश्वः आदिवासरः भानुवासरः आदिवासरः। अद्य गुरुवासरः, प्रपरह्यः सोमवासरः सोमवासरः आसीत्। इदानीं भवद्भिः प्रारम्भं कुर्वन्तु। सरस्वती महोदय, अद्य सोमवासरः, श्वः मङ्गलवासरः, परश्वः बुधवासरः, परप्रह्श्वः प्रपरश्वः प्रप्रश्वः प्रपरश्वः प्रपरश्वः गुरुवासरः, अद्य सोमवासरः, ह्यः भानुवासरः भानुवासरः आसीत्, परह्यः शनिवासरः आसीत्, परह्यः शुक्रवासरः आसीत्। कृष्णमहोदय, अद्य गुरुवासरः अस्ति, श्वः शुक्रवासरः भविष्यति, परश्वः शनिवासरः भविष्यति, प्रपरश्वः भानुवासरः भविष्यति, अद्य गुरुवासरः, ह्यः बुधवासरः आसीत्, परह्यः मङ्गलवासरः आसीत्, प्रपरह्यः सोमवासरः आसीत्। अद्य मङ्गलवासरः अस्ति, श्वः बुधवासरः भविष्यति, परश्वः गुरुवासरः भविष्यति,
प्रपरस्वः शुक्रवासरः भविष्यति ह्यः सोमवासरः आसीत् परह्यः रविवासरः रविवासरः आसीत् प्रपरह्यः शनिवासरः आसीत् प्रसूना अद्य बुधवासरः अस्ति श्वः गुरुवासरः भविष्यति परश्वः शुक्रवासरः भविष्यति प्रपरश्वः शनिवासरः भविष्यति अद्य बुधवासरः अस्ति ह्यः मङ्गलवासरः आसीत् परह्यः सोमवासरः आसीत् प्रपरह्यः भानुवासरः आसीत् अद्य गुरुवासरः श्वः अहम् आपणं गच्छामि ह्यः मन्दिरं गतवती प्रपरश्वः वृद्धाश्रमं गच्छामि प्रपरह्यः भारतं गतवती परह्यः बेङ्गलूरुनगरं गतवती परश्वः मधुरभक्ष्यं खादामि इस् इट् खादामि आर् खादिष्यामि खादिष्यामि सर् सो इट् इस् फ्यूचर् नो सो खादिष्यामि यस् मेम् सरस्वती अद्य अहं संस्कृतं पठामि श्वः कार्यालयं गमिष्यामि परश्वः मन्दिरं गमिष्यामि परश्वः अद्य संस्कृतं पठामि ह्यः भोजनं खादामि भोजनं कृतवती भोजनं कृतवती ऐ एट् नो या कृतवती परह्यः विद्यालयं गतवती परह्यः मित्रं मिलितवती अद्य कार्यालयं गच्छामि श्वः मन्दिरं गमिष्यामि परश्वः चलनचित्रमन्दिरं गमिष्यामि प्रपरश्वः कार्यालयं पुनः गमिष्यामि ह्यः मन्दिरं गतवान् परह्यः आपणं गतवान् प्रपरह्यः मन्दिरं पुनः गतवान् ओके अद्य भोजनं खादामि श्वः कार्यालयं गमिष्यामि परश्वः हैदराबाद गमिष्यामि प्रपरश्वः संस्कृतं पठिष्यामि ह्यः
संस्कृतं पुनः गतवान् संस्कृतं पठितवान् पठितवान् ओ सारि पठितवान् क्षम्यतां पठितवान् परह्यः परह्यः बालकेन्द्रं गतवान् बालकेन्द्रे गतवान् परह्यः अहं उत्थितवान् उत्थितवान् प्रसून अद्य ग्रन्थालयं गमिष्यामि गच्छामि श्वः कार्यालयं गमिष्यामि परश्वः आपणं गमिष्यामि परश्वः उद्यानं गमिष्यामि यः फलं खादितवती परह्यः मन्दिरं गतवती परह्यः विद्यालयं गतवती परमेश्वरन् महोदय अस्ति तत्र वक्तुं शक्यते वा महोदय हलो हा अद्य अहं कार्यालयं गच्छति गच्छामि सोरि गच्छामि श्वः अहं मन्दिरं गमिष्यामि परश्वः अहं संस्कृतं पठिष्यामि परपरश्वः अपि अहं संस्कृतं पठिष्यामि ह्यः अहं मन्दिरं गतवान् परपरेह्य अहं मित्रस्य गृहं गतवान् परपरेह्य अहं मम पत्न्या सह आपणं गतवान् गतवान् ह्यः बुधवासरः आसीत् अद्य गुरुवासरः अस्ति तावदेव सरस्वती महोदय किञ्चित् वदतु बेङ्गलूरुनगरं सुन्दरम् आसीत् इदानीं बेङ्गलूरुनगरं सुन्दरं नास्ति पूर्वम् अहं बलवान् आसीत् बलवती आसीत् अद्य अहं बलवती न अस्मि न अस्मि कृष्णमहोदय अन्म्यूट् कृत्वा अद्य इदानीं संस्कृत Hmm.
संस्कृत पठितुं शक्नोति शक्नोमि इदानीम् अहं संस्कृतं पठितुं शक्नोमि अहम् इदानीं संस्कृतं पठितुं शक्नोमि अद्य संस्कृतं पठितुं सम्यक् शक्नोमि So you had to say पूर्वं संस्कृतं पठितुं न सम्यक् न सम्यक् पठितुं न शक्तवान् न शक्तवान् इदानीं सम्यक् संस्कृतं सम्यक् पठितुं संस्कृतं शक्नोमि अनिलमहोदय इदानीं अहं युवकः अस्ति यः अहं बालकः अस्ति युवकः नास्ति बालकः आसीत् ओ आसीत् बालकः आसम् अहं बालकः आसम् युवकः न आसम् प्रसून I'm thinking about the words so to say what do you say for memory ज्ञापकम् पूर्वं स्मरणं पूर्वं फोर् वी डोण्ट् यूस् अहं रैट् मम ज्ञापकं पूर्वं मम स्मरणशक्तिः सम्यक् आसीत् अद्य सम्यक् नास्ति किमर्थं बहु चिन्तिता वा अस्तु परमेश्वरन् महोदय इदानीं वातावरणं सम्यक् अस्ति पूर्वं वातावरणं सम्यक् नास्ति शिम्लानगरे एकः बृहत् मूर्तिः अस्ति हनुमतः भवन्तः समयः मिलति चेत् तत्र गच्छन्तु हनुमन्तं दर्शयन्तु बहु सम्यक् अस्ति अहं शिम्लानगरं गतवती मम पुत्रः पुत्री च मम साकम् आगतवन्तः यूस् च उपयुज्य सरस्वती रामः लक्ष्मणः सीता च वनं गतवन्तः अहं माता पत्नी च वाराणसीनगरं गतवान् गतवन्तः वाराणसीनगरं माता पत्नी च वाराणसीनगरं गतवन्तः अहं
पत्नी पुत्र पुत्री च स्वः हैदराबाद गमिष्यामः अहं माता पिता च तिरुपतिनगरं गतवन्तः सेण्टेन्स् प्रसन्न सेन् अहं माता पिता च तिरुपतिनगरं गतवन्तः गतवती और गतवन्तः अहं गतवती अहं गतवती वयं गतवन्तः वयं गतवन्तः ओके परमेश्वरन् महोदय अहं मम पत्नी मम पुत्रः च केरलनगरं गतवन्तः अहं गतवान् मम पत्नी पुत्रः च अहं संस्कृतं पठामि अहं कन्नडा अपि पठामि कन्नडभाषामपि पठामि अहं तमिळुभाषां पठामि अहं तेलुगुभाषाम् अपि पठामि सरस्वती मम मातृभाषा तेलुगु अहं तमिळं भाषा अपि वदामि अहं मन्दिरं गच्छामि अहं चलनचित्रम् अपि गच्छामि चलनचित्रमन्दिरमपि गच्छामि चलनचित्रमन्दिरमपि गच्छामि चलनचित्रं देन् दृश्य दृष्टामि अहं मारवाड़ीभाषा वदामि अहं बङ्गालीभाषा अपि वदामि अहं आङ्ग्लं भाषा अपि वदामि भाषाम् अपि वदामि हिन्दीभाषां न वदति अहम् अपि हिन्दीभाषा सर्वभाषापारङ्गतः वा इदानीं बेङ्गलूरुनगरे अस्ति ततः कन्नडमपि वक्तुं कन्नड भाषां नास्ति न वक्तव्यं कन्नडभाषा अपि पठामि सम्यक् प्रसून अहं बेङ्गलूरुनगरं गच्छामि अहं हैदराबाद् नगरम् अपि गच्छामि परमेश्वरन् महोदय अहम् अन्नं खादामि अहं रोटिकाम् अपि खादामि नगरे बालकाः सन्ति नगरे बालकाः एव सन्ति वाट् इस् एव ओन्लि सरस्वती अहं महिला विद्यालयं पठितवती अत्र
బాలికా ఏవ అహం మహిళా విద్యాలయే ఏవ పఠితవతీ తత్ర బాలికాః ఏవ ఆసం బాలికాః ఏవ ఆసం వృక్షే బహు ఖగాః సంతి వృక్షే శుకః ఏవ శుకాః సంతి శుకాః ఏవ సంతి వృక్షః అనేక పత్రాణి సంతి వృక్షే అనేక పత్రాణి సంతి వృక్షే ఏవ ఏక పక్షి అస్తి ఏకః ఏవ ఏక ఏవ పక్షి అస్తి పక్షి అస్తి ప్రసూన్ వృద్ధాశ్రమం వృద్ధాః సంతి వృద్ధాశ్రమే వృద్ధాః సంతి So we'll say for both male and female as Ruddhah or if we are saying to, okay. Ruddhashrame, only for male also we'll say Ruddhah, right? Then both Ruddha, are the usual practices to say in Pulinga. You can say in Strilinga also, it's okay. Okay. వృద్ధాశ్రమ వృద్ధాః ఏవ సంతి వృద్ధాః ఏవ సంతి పరమేశ్వర అన్మ్యూట్ नास्ति वा परमेश्वरन महोदय परमेश्वर महोदय अनम्यूट करोतु नास्ति దాని బాలకః పుస్తకం దదాతి సహ పుస్తకం దదాతి సహ కందుకం దదాతి సా కందుకం దదాతి సా పత్రం దదాతి
महिला पात्रं ददाति बालकौ बालकौ पुस्तकं पुस्तके दत्तः बालिके पुस्तके दत्तः बालकाः पुस्तकान् ददति पुस्तकानि ददति बालकाः पुस्तकानि ददति एवमेव सरस्वती महोदय सेम वर्ड ददाति You can use this also. Dadati you use actually. There's a difference in Danikaha Bhikshukaya you have to say. Bhikshukaya, I guess that's it. Bhikshukaya Dhanam Dadati Danikau Dhanam दत्तः धनिकाः धनं ददति एक्चुअली आई डोंट अंडरस्टैंड व्हाट व्हाई इज इट डिफरेंट दत्त ददति सिंगुलर ड्यूअल एकवचनं द्विवचनं बहुवचनं ओके शिवः वरं ददाति शिवौ वरं दत्तः शिवाः वरं ददति Dadati means give, right? Dadati. Dadati is singular. Dattaha is dvivachana. True. Dadati. Bahuvachana. And Dadati means give, right? Aham it will become Dadami. So let me use something else. ओके बालकः पुस्तकः ददाति पुस्तकं ददाति बालकौ पुस्तके दत्तः एण्ड् बालकाः पुस्तकानि ददति Dadati is a little different word. Generally, it is dadanti. It should be anti. That's why I added this to that sheet. Mata bhojanam dadati. Mata bhojanam dadati. Mat. अदरवाइज यूज जननी जननी भोजनं ददाति जनन्यौ जनन्यौ भोजनं दत्तः जनन्यः जननी जनन्यः Is it Jananyaha? Janani, Jananyam, Jananyaha. Jananyaha Bhojanam Dadati. Dadati. Parameshwaran Mahode? Pita Ubadesham Dadati. Pitaraha Ubadesham Dadati. Dadati. Balakaha Pustakam Dattavan.
बालिका पुस्तकं दत्तवती. सरस्वती महोदय. I should use the same sentence what I said before. No, it's okay. Pita. What is gift? Upahar. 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 Upaharam. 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 Dattavan. Pita. Mata. Upaharam. Dattavati. पितरौ उपहारं दत्तवन्तौ. मातरौ उपहारं दत्तवत्यौ. पितरः उपहारं दत्तवन्तः. मातरः उपहारं दत्तवत्यः. So shall we go to the next word? Tishtati. Tishtati. Is it tishtati or sthitavan? Tishtati. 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 Okay. Ramaha. Asane tishtati. Ramah asane stitavan. Sita asane stitavati. Ramau asane tishtataha. Ramau asane stitavantau. Sita, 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 Asane, Stitavatyau, Ramah, Asane, Tishtanti, Ramah, Asane, Stitavantaha, Sita, Asane, Tishtanti, Sitah, Asane, Stitavatyah. बालकः उपविशति. बालकः उपविष्टवान्. बालिकाः उपविष्टवती. बालिका उपविष्टवती. बालिका उपविष्टवती. बालिकाओ बालकौ बालकौ उपविशतः. बालकौ उपविष्टवन्तौ. बालिके उपविष्टवत्यौ. बालकाः उपविशन्ति. बालकाः उपविष्टवन्तः. बालिकाः उपविष्टवत्यः. प्रसून. स्थापयति. व्हाट इज स्थापयति? प्लेस. टू प्लेस. कीप. कीप समथिंग अप टू प्लेस. ओ. बालकः उत्पेटिके कंदुकं स्थापयति. नेक्स्ट वन इज बालिका उप उत्पेटिके कंदुकं उत्पीठिकायां उत्पीठिकायां कंदुकं स्थापितवान्. स्थापितवती. बालिका स्थापितवती. बालकः स्थापितवान्. स्थापितवान्. Next one is Tapayataha, right?
बालकौ उत्पेटिकायां कन्दुकं स्थापयतः बालिके उत्पेटिकायां कन्दुकं स्थापयतः नो फॉर फीमेल बालकाः उत्पेटिकायां कन्दुकं स्थापितवन्तः बालिकाः उत्पेटिकायां कन्दुकं स्थापितवन्त्यः स्थापितवत्यः परमेश्वरन् महोदय महोदय नास्ति वा तत्र नो वन् एल्स् इस् देयर् या गृह्णाति सरस्वती गृह्णाति कृष्णः शुकः गृह्णाति शुकं बिकास् द्वितीया विभक्ति कृष्णः शुकं गृह्णाति कृष्णः शुकं गृहीतवान् राधा शुकं गृहीतवती कृष्णौ शुकं गृहीतः कृष्णं गृहीतः गृह्णीतः गृह्णीतः कृष्णौ शुकं गृहीतवन्तौ राधे शुकं गृहीतवत्यौ कृष्णाः शुकं गृह्णन्ति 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 कृष्णाः शुकं गृहीतवन्तः राधाः शुकं गृहीतवत्यः क्रीणाति बालकः आपणे क्षीरं क्रीणाति बालकः आपणे क्षीरं क्रीतवान् बालिका आपणे क्षीरं क्रीतवती बालकौ आपणे क्षीरं क्रीणीतः बालकौ आपणे क्षीरं क्रीतवन्तौ बालिके आपणे क्षीरं क्रीतवत्यौ बालकाः आपणे क्षीरं क्रीणन्ति बालकाः आपणे क्षीरम् अक्रीणन् बालकाः आपणे क्षीरं क्रीतवन्तः बालिकाः आपणे क्षीरं क्रीतवत्यः अनिलमहोदय मुनि ध्यानं शक्नोति ध्यानं कर्तुं ध्यातुं ध्यानं शक्नोति ध्यानं कर्तुं शक्नोति ध्यातुं शक्नोति ओके ध्यानं कर्तुं शक्नोति मुनि ध्यानं कर्तुं शक्तवान्
देवी ध्यानं कर्तुं शक्तवती मुनी शक्नुतः ध्यानं कर्तुं शक्नुतः मुनी ध्यानं कर्तुं शक्तवन्तौ देव्यौ ध्यानं कर्तुं शक्तवत्यौ मुनयः शक्नुवन्ति मुनि मुनय ध्यानं कर्तुं शक्नुवन्ति मुनयः मुनयः ध्यानं कर्तुं शक्तवन्तः देव्यः ध्यानं कर्तुं शक्तवत्यः प्रसून Shall we go to Madhyama Purusha? Okay. Dadati is Prathama Purusha. Dadasi. Tvam. Tvam. Lekhanim Dadasi. Tvam Ankanim Dadasi. Tvam Vastram Dadasi. Tvam chamasam dadasi. Astava prasuna. Tvam ankanam dadasi. Next one is daptaha, right? Dattavan dattavati. Okay. Tvam ankanam dattavan. So it would be same tvam for male and female. Dattavan is pullingam. Dattavati. No, we'll be using tvam only for both, right? Ha, tvam. Tvam, okay. Tvam ankanam dattavati. Ankanim. Ankanim. Oh, ankanim dattavati. Tvam ankanim dattavan. Tvam. Yuvam. Yuvam ankanim dattaha. Yuvam ankanim dattavantau. Yuvam ankanim dattavatyau. Yuyam. Yuyam ankanim datta. Yuyam ankanim dattavantaha. Yuyam ankanim dattavatyaha. Sarasvati. Is it that for the pulling and strilling in past tense, for first person and second person, it is the same thing? This one are you asking? Yeah, like for example, dattavan, dattavati. Huh. Even for first person, it was same, right? Huh, same. Aham dattavan, dattavati. There also, in Uttama Purusha also, it is the same form. Bhavan tishtasi. I can say that, right? Bhavan tishtasi. Bhavan tishtasi. Bhavan is generally third person, Bhavan, right? Bhavan na. Tvam neva. Tvam. Tvam eva tishtasi. Bhavan na tishtasi. Bhavan tishthati. Tvam tishtasi. Tvam tishtasi. Tvam stitavan. Tvam stitavan. Tvam stitavati. Yuvam tishtataha. Yuvam stitavantau. Yuvam stitavatyau. Yuyam tishtata. Yuyam stitavantaha. Yuyam stitavatyaha. Stitavatyaha. Tvam pratahkale upavishasti. Tvam
प्रातःकाले उपविष्टवान् त्वं प्रातःकाले उपविष्टवती यूयं प्रातःकाले उपविशयः उपविशतः यूयं प्रातःकाले उपविष्टवन्तौ यूयं प्रातःकाले उपविष्टवत्यौ त्वं यूयं युवां युवां प्रातःकाले त्वं युवां यूयं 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 प्रातःकाले उपविशत यूयं प्रातःकाले उपविष्टवन्तः यूयं प्रातःकाले उपविष्टवत्यः त्वं पत्राणि स्थापयसि त्वं पत्राणि स्थापितवान् त्वं पत्राणि स्थापितवती स्थापितवती त्वं न युवां युवां स्थापयतः युवां स्थापितवन्तौ युवां स्थापितवत्यौ यूयं स्थापयतः यूयं स्थापितवन्तः यूयं स्थापितवत्यः What is grihani grihana grihanasa means to grab something to take prasuna you can try this if you find it difficult you can try this grihanasi vam you ओके त्वं त्वं वस्त्रं क्रीणासि ओके त्वं वस्त्रं क्रीणासि त्वं वस्त्रं क्रीतवान् त्वं वस्त्रं क्रीतवती युवा वस्त्रं क्रीणीतः युवां वस्त्रं क्रीतवन्तौ युवां वस्त्रं क्रीतवत्यौ यूयं वस्त्रं क्रीणीता युवां सोरि यूयं वस्त्रं क्रीतवन्तः यूयं वस्त्रं क्रीतवत्यः अहं फलं ददामि अहं फलं दत्तवान् अहं फलं दत्तवती आवां फलं दत्त्वा दत्वः आवां फलं दत्तवन्तौ आवां फलं दत्तवत्यौ वयं फलं दत्मः वयं फलं दत्तवन्तः वयं फलं दत्तवत्यः उपविशामि उपविशामि तिष्ठतु उपविशामि अहम् उपविशामि डू आई हैव टू मेक अ सेंटेंस और जस्ट उपविशामि इज एनफ मेक अ सेंटेंस इफ यू कैन मेक अ सेंटेंस अहम् आसन्दे उपविशामि अहम् आसन्दे उपविशामि अहम् कटे उपविशामि अहम् मञ्चे उपविशामि अहम् आसन्दे उपविशामि अहम् आसने उपविशामि अहम् आसने उपविष्टवान् अहम् आसने उपविष्टवती
आवाम आवाम आसने उपविशावः आवाम आसने उपविष्टवन्तौ आवाम आसने उपविष्टवत्यौ यूयम् अहम् वयम् वयम् आसने उपविशामः वयम् आसने उपविष्टवन्तः वयम् आसने उपविष्टवत्यः ओके अहम् प्रातःकाले पञ्चवादने तिष्ठामि अहम् उत्तिष्ठामि तिष्ठामि I get up तिष्ठामि means I stay sit down Oh, that is a different word ut upasarga is added you can use that uttishtham okay. pratahkale panchavadane aham uttishtham aham pratidinam pratahkale panchavadane uttishtham okay aham pratidina pratahkale shatavadane sthitva uttitavan here it will become uttitavan uttitavan okay अहं प्रातःकाले प्रतिदिनं षड्वादने उत्थितवती आवां प्रातःकाले पञ्चवादने प्रतिदिनं उत्तिष्ठावः राइट उत्तिष्ठावः ओके आवां प्रतिदिनं प्रातःकाले षड्वादने उत्थितवन्तौ अहं आवां प्रतिदिनं प्रातःकाले षट्वादने उत्थितवत्यौ वयं प्रतिदिनं प्रातःकाले पञ्चवादने उत्तिष्ठामः वयं प्रतिदिनं प्रातःकाले षट्वादने उत्थितवन्तः वयं प्रतिदिनं प्रातःकाले षट्वादने उत्थितवत्यः स्थापयामि स्थापयामि वा क्रीणामि वा किं कर्तुम् इच्छसि एनीथिंग इज फाइन अहम् ओके क्रीणामि अहम् क्षीरं क्रीणामि अहं क्षीरं क्रीतवान् अहं क्षीरं क्रीतवती अहं आवां क्षीरं क्रीणीवः आवां क्षीरं क्रीतवन्तौ आवां क्षीरं क्रीतवत्यौ वयं क्षीरं क्रीणीमः वयं क्षीरं क्रीतवन्तः वयं क्षीरं क्रीतवत्यः क्रीतवत्यः अस्तु I rewrote the story using the words rewrote no? okay we will do that then we will do this in 5 minutes we will finish this and we will listen to your story Atra, in this picture, can you all see? Balakaah kandukena kridanti. Balakaah kriditum icchati. गजः चलति चलन्ति what form is क्रीडितुं to play गजः धावितुं इच्छति पिंजरः is baby हां
baby elephant. Punjaraha api bhavitum icchati. Nate taratum icchati. Ha. Atra. Gajaha. Gajaha snatum icchanti. Icchanti. Atra? Gaja gajaha chalitum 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 icchati. Tadanantaram gajaha patrani khaditum icchanti. Ha. Janaha chaturangam kriditum icchanti. Ha. Chaturangam chaturangam क्रीडितुमिच्छन्ति युवकाः पर्वतं चलितुम् इच्छन्ति आरोहन्तुम् अस्तु वा इच्छन्ति पुरुषः सोपानं सोपानं आरोहितुम् इच्छति इच्छति बालकाः चालयितुं चालयन्ति इदानीं सरस्वत्याः कथां शृण्मः एषा कथा मम जीवनानुभवात् कथा सः अनुभवः एकस्याः घटनायाः भूतवान् सा एकस्य घटनाः घटनायाः भूतवान् सः व्हाट डू यू वांट टू से देयर बिफोर आई रोट अभवत् मम जीवने अभवत् जीवने अभवत् वा अभवत् सो द इन्सिडेंट हैपेंड ओके स अनुभवः अभवत् अभवत् इज ओके इज ओके ओके सो आई वांट आई चेंज एवरीथिंग ओके सा घटना चत्वारिंशत् वर्षेभ्यः पूर्वं भूतवती so what should I say? Abhavat. Abhavat. Okay. Abhavat. Bhutavan, Bhutavati for when you are talking about Pullingam and Strilingam. Okay. It's not, here you are not using Pullingam or Strilingam. This happened Abhavat. Long ago, that's what you are saying. No? Uh-huh. Okay. Thavad, Vayam, Chennai, Nagare, उषितवन्तः मम अग्रजायाः विवाहार्थं चेन्नैतः तिरुमलां रेलयानेन गन्तुं वयं कारयानेन अवस्थानं गतवन्तः कारयानेन गतवन्तः गतवन्तः स्टेशन् टु द स्टेशन् अवस्था
यस्मात् गृहे बहुजनाः आसन् तस्मात् गृहतः वयम् अनेकगणाः अवस्थानं गतवन्तः. अवस्थानं कृतवन्तः वुड् बि प्रापर् एक्चुअली. अवस्थानं कृतवन्तः. अवस्थानं इस् स्टेशन् टु गो टु द स्टेशन् कृतवन्तः. अवस्थानं कृतवन्तः. अदर्वैस् कार्यानेन गतवन्तः. ओके, कार्यानेन गतवन्तः. अन्त्यगणे मम मातापितरौ द्वे भगिन्यौ च आसन्. ते समये अवस्थानं न गतवन्तः. सर्वेषां यानपेटिका चीटिकाः मम पित्रा आसन्. ते रेलयाने न सर्वेषां यानचीटिका यानचीटिकाः सर्वेषां यानचीटिकाः मम पितुः समीपे आसन्. पितुः समीपे आसन्. पितुः समीपे आसन्. ते रेलयानेन न लब्ध्वा वयम् अतीव दुःखम् अनुभवत्यः. अनुभूतवन्तः. अस्माकं धनं न आसीत् अस्माकं समीपे. अस्माकं समीपे. भोजनम् अपि न आसीत्. वयम् अतीव बुभुक्षा अनुभवत्यः. अनुभूतवत्यः. Yeah, we were only, I'm talking only about sisters, right? Okay. So, Anubhutavatya. Pratakale shatvatanataha sayankala paryantam vayam kinchit bhojanam api na kaditavatya. So rest of the things is the same. Na kaditava aham. प्रमुखं पाठं अन्नं परब्रह्मं स्वरूपम् इति ज्ञातवती. तद्दिनात् अहम् अन्नं न व्ययते. सम्यक्. बहु सम्यक् कृतवती. My assignments are not corrected. I don't know why. Yours not corrected? I'll check. Like from past 3-4 weeks, I guess. Okay, I'll correct. Yeah, same thing. I think it's we're running slow. Same thing. I think for the past 3 times, I think 3 iterations. Okay, I'll check. Actually, maybe shortage of people to do the correction. Let me check. And I will be on vacation for a month.
Already you are in vacation. Only past two classes you have come. For a month. So I may not be able to write that assignment also. But currently homeworks are small enough, so simple. It doesn't take much time. It's good. Yeah. Actually, if you're on vacation, you should be doing more homework. Our school. No, I'll be busy. Everybody's. Everybody's homework will be done by Prasuna because she is on a holiday. Next week, maybe I can attend, but after that, for a month, I may not attend the classes also. That's good. Shall we do the Mangala Shlokam? Sarve bhavantu sukhinah, sarve santu niramayah, sarve bhadrani pashyantu, ma kaschid dukha bhag bhavet. Om Shanti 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 Hari.